వందే సంస్కృత మాతరం సంస్కృతమాతరం సర్వే్యుప్రభాం స్వస్తి శ్రీప్లవనామ సంవత్సర మార్గశీర్షశుక్ల ప్రథమాదివాసరయ వింశ్రతమవర్షస్ డిసెంబర్ పంచమ దినాంకస్య వార్తాసు భవతాం సర్వేషాం హార్దం స్వాగతం సంస్కృత భారతి తెలంగాణ సంప్రతి వాత ప్రవాచిక సాయి సరస్వతి వార్తా సరస్వతీ వార్తపాదక సామలమోహన అద్యన వార్త ప్రపంచు దేశు ప్రవిష్టన్రాన్ కరోనా ఏతావత అపి ఏతీన మరణం న ప్రాప్తవాన్ ఏతస్మా ఏత్యి ఓమిక్రాన్ కీటాణో వ్యాప్తి వేగేన అస్తి

आदिष्टवान् आसीत् भद्राचलम् ओण्टिमिट्टदेवालययोः श्रीरामनवम्याः अवसरे सीतारामकल्याणार्थं प्रतिवर्षे कोटि अक्षतानां निमित्तं पूर्वगोदावरीजनपदस्य कोरुकोण्डाग्रामस्य कल्याणम् अप्पाराव् महोदयः स्वीयभूमौ व्रीहिसस्य संवर्धनं करोति अस्य वर्षस्य स्वीयव्रीहिक्षेत्रे गतशुक्रवासरे भक्ताः श्रीरामः जाम्बवान् आञ्जनेयः सुग्रीवः अङ्गदः इत्यादिवेषधारिणः भूत्वा व्रीहिधान्यसञ्चये भागं गृहीतवन्तः इति तेलङ्गाणायाः वरङ्गल् नगरे द्विसहस्रशय्यात्मकां महावैद्यशालाम् एकां निर्मातुं राज्यसर्वकारः ह्यः एकादशशतकोटिरूप्यकाणि व्ययीकर्तुं संसिद्धः अभवत् इति वार्ताः अद्यतनं सुभाषितम् जन्मप्रभृति यत् किञ्चित् चेतसाधर्ममाचरेत् सर्वं तु निष्फलं याति एकहस्ताभिवादनात् भावः जन्मतः आरभ्य अस्माभिः समाचरितेन धर्मेण सम्पादितं पुण्यं सर्वमपि केवलम् एकहस्तेन ज्येष्ठानाम् अभिवादनात् विनश्यति अर्थात् ज्येष्ठानाम् अभिवादनं सर्वदा हस्तद्वयेन कुर्यात् इति अस्तु श्वः प्रभाते नूतनवार्ताभिस्सह पुनर्मेलिष्यामः तावत्पर्यन्तं मङ्गलं भवतु धन्यवादाः जागृह भारतीय वे राष्ट्रे जागृयाम